नमः शिवाय। द्वादश ज्योतिर्लिंग स्तोत्रम। सौराष्ट्र देशे विश्वदेव तिरोमेव ज्योतिमयां चन्द्रकलावसन्तं भक्तप्रदानाय कृपावत्तिनन्दं सोमनाथं शरणं प्रपदेव। श्रीशैलसिंहे विविध प्रसङ्गे शशाद्रिसिंहे अपि सदा वसन्तं तमूर्जनं मल्लिकापूर्वमेनं नमामि संसारसमुद्रसेतुम्। अवन्तिकायां विहितवतरं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्यु परिरक्षणार्थं वन्दे महाकालो महासुरेशम्। कावेरीकानमद्वय पवित्रे समागम सज्जनदारुणाय तदैव मां धात्रिपुरे वसन्तं ओङ्कारमिशं शिवमेकमिदे पुरवत्तरे प्रज्वलिका निधान सदा वसन्तं गिरिराजसमेतं सुरासुरराजितपदपद्मं श्रीवैद्यनाथं तमहं नमामि। अङ्गाकिनी साकिनिका समाजे निषेवनं मनं पिशिताश्च सदैव भीमादिपदप्रसिद्धं तं शङ्करं भक्तहितं नमामि। श्रीताम्रपर्णिजलराशियोगिनिबोदेव सेतुं विशिखरै शङ्खै श्रीरामचन्द्रेण समर्पितं तं रामेश्वराखं नियतं नमामि। आमे सदङ्गे नगरे होतिरोमेव विभूषिताङ्गं विविधैश्च भोगैः तद्भक्तिमुक्तिपदमीशमेकं श्रीनागनाथं शरणं प्रपदेव। सानन्दमानन्दवने वसन्तं अनन्दकन्दं हतपापवृन्दं वाराणसीनाथमुनाथनाथं श्रीविश्वनाथं शरणं प्रपदेव। सौहार्द्रशिष्ये विमले वसन्तं गोदावरीतीरोपवित्रदेशे अद्यस्यनाथपादकं काशुनाथं प्रयाति त्वं त्र्यम्बकमीशमिदे। महाद्विपास्ये च दतिरमन्तं तं पूजयवनं सततं मुनीन्द्रै सुरासुरैः महोरोगाढुवै केदारमिशं शिवमेकमिदे। इलापुरे रम विशालोकेऽस्मिन् सुम्मूलसन्तं च जगदरनयं वन्दे महोदरदरसभवं श्रीकृष्णेश्वराखं शरणं प्रपदे। जयति मां दादाश्लिङ्गागणं शिवात्तनं भक्तमिदं क्रमेण तत्रां पतितामनुज्योति भक्तया फलं तदलकय निजं भयेत्यो। ॐ नमः शिवाय शङ्कराय कारणत्राय हेतवे निवेदयामि जग्मानं रङ्गनिवरमेश्वर महादेव महात्राणो महायोगी महेश्वरो महापापहरं देव सकलाय नमो नमः। ॐ धम्मकं नजामहे सुगन्धिं पुष्टिवर्धनं उर्वारीमिव वन्दनात् मृत्युमक्षरमामितात्। ॐ नमः शिवाय नमः।